हरिः ॐ परिणो रुद्रस्य हेतुर्वृणक्तु परित्वेषस्य दुर्मदिरघायोः अवस्थिरामगवभ्यस्तनुष्वमीढ्वस्तोकायतनयाय मृडय स्तुहि श्रुतं गर्तसदयुवानं मृगन्न भीममुपहत्नुमुग्रम् मृडाचरित्रे रुद्रस्त्ववानो अन्यन्ते अस्मिन्निव पन्तु सेनाः मीढुष्टमशिवतमः शिवो नः सुमना भव परमे वृक्ष आयुधन्निधाय कृत्तिं वसानाचरपिनाकं बिभ्रदागहि अर्हन् बिभर्षि सायकानि धन्व अर्हन्निष्कय्यजतं विश्वरूपम् अर्हन्निदन्दयसे विश्वमभ्भुवं न वा ओजीयो रुद्रत्वदस्ति त्वमग्ने रुद्रो असुरो महो दिवस्त्वगुंशर्धो मारुतं वृक्षैषिषे त्वं वातैररुणैर्यासि शङ्गयस्त्वं पूषा विधतः पासि नुत्मनाः आभो राजानमध्वरस्य रुद्रगुं होतारगुं सत्ययजगुं रोदस्योः अग्निं पुरातनयुत्नो रचित्ताद्धिरण्यरूपमवसे कृणुध्वम् ॐ तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात् ॐ तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात् हरिः ॐ